श्री गुरुभ्यो नमः। हरिः ॐ। नरसिंह कवचं वक्षे प्रह्लादेनोदितं पुरा सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनं सर्वसंपत्करं चैव स्वर्गमोक्षप्रदायकं ध्यात्वा नृसिंहदेवेशं हेमसिंहासनस्थितम् विवृतास्यं त्रिनयनं शरत् इन्दुसमप्रभं लक्ष्म्यालिङ्गितवामाङ्गं विभूतिगुरुपाश्रितं चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं श्रियासुशोभितो रक्षं रत्नकेयूरमुद्रितं तप्तकाञ्चनसङ्काशं पीतनिर्मलवाससं इन्द्रादीसुरमौलिष्टस्फुरण्माणिक्यदीप्तिभिः विराजित पदद्वन्द्वं शङ्खचक्रादिहेतिभिः गरुत्मता च विनयात् स्तूयमानं मुदान्वितं स्वहृत्कमलसंवासं कृत्वा जुकवचं पठेत् नृसिंहो मे शिरः पातु लोकरक्षात्मसंभवः सर्वगोपिस्थं भवासफलं मे रक्षतु ध्वनिं नृसिंहो मे दृशो पातु सोमसूर्याग्निलोचनः स्मृतिं मे पातु नृहरिमुनिवर्यस्तुतिप्रियः नासां मे सिंहनासस्तु मुखं लक्ष्मीमुखप्रियः सर्वविद्यादिपः पातु नृसिंहो रसना मम वक्त्रं पात्म इन्दुवदनः सदा प्रह्लादवन्दितः नृसिंहः पातु मे कण्ठं स्कन्दो भूभरणान्तकृत् दिव्यास्त्रशोभितो भुजो नृसिंहः पातु मे भुजौ करौ मे देवा वरदो नृसिंहः पातु सर्वतः हृदयं योगि साध्यश्च निवासं पातु मे हरिः मध्यं पातु हिरण्याक्षावक्षकुक्षिविदारणः नाभिं मे पातु नृहरिः स्वनाभी ब्रह्मसंसुताः ब्रह्माण्डकोटयः कट्यां यस्यास्यो पातु मे कटीं गुह्यं मे पातु गुह्यानां मन्त्राणां गुह्यरूपदृक् ऊरुमनोभावः पातु जानुनी नररूपदृक् जङ्घे पातु धरा भारा हर्ता योऽस्यौ नृकेसरी सुरराज्यः प्रदः पातु पादो मे नृहरीश्वरः सहस्रशीर्षा पुरुषः पातु मे शर्वसस्तनुम् महोग्रः पूर्वतः पातु महावीराग्रजोऽग्नितः महाविष्णो दक्षिणेतो महाज्वालस्तु नैऋतौ पश्चिमे पातु सर्वेशो दिशि मे सर्वतो मुखः नृसिंहः पातु वायव्या सौम्यं भीषणविग्रहः ईशान्यं पातु भद्रो मे सर्वमङ्गलदायकः संसारभयदः पातु मृत्योर्मृत्योर्नृकेसरी इदं नृसिंहकवचं प्रह्लादमुखमण्डितं भक्तिमान्यः पटे नित्यं सर्वपापै प्रमुच्यते पुत्रवान् धनवान् लोके दीर्घायुरुपजायते यं यं कामयते कामं तं तं प्राप्नोत्यसंशयम् सर्वत्र जयम् आप्नोति सर्वत्र विजयी भवेत् भूम्यन्तरिक्षदिव्यानां ग्रहाणां विनिवारणम् वृश्चिकोरकसम्भूतापिशापहरणं परम् ब्रह्मराक्षसयक्षाणां दुरोत्स्कारणकारणम् भूर्जे वा तालपत्रे वा कवचं लिखितं शुभम् करमूले धृतं येन सिद्धयुः कर्म सिद्धयः देवासुरमनुष्येषु स्वं स्वम् एव जयं लभेत् एकसन्ध्यं त्रिसन्ध्यं वा यः पठेत् नियतो नरः सर्वमङ्गलमाङ्गल्यं भुक्तिं मुक्तिं च विन्दति द्वात्रिंशतिसहस्राणि पठे चोद्धात्मभिर्नृभिः कवचस्यास्य मन्त्रस्य मन्त्रसिद्धिप्रजायते अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणाम् तिलकं बिभ्रयात्यस्तु तस्य ग्रहभयं हरेत् त्रिवारं जपमानस्तु दत्तं वार्याभ्यमन्त्रचा प्राशयेद्यं नरं मन्त्रं नृसिंहं ध्यानमाचरेत् तस्य रोगः प्रणश्यन्ति ये च स्योः कुक्षिसम्भवाः किमत्र बहुनोक्तेन नृसिंहा सदृशो भवेत् मनसा चिन्तितं यस्तु सा तच्चाप्नोत्यसंशयम् गर्जन्तं गर्जयन्तं निजभुजपटलं स्फोटयन्तं हटन्तं दीप्यन्तं तापयन्तं दिवि विविदितिजं क्षेपयन्तं क्षिपन्तं क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं भरन्तं
वीक्षन्तं घूर्णयन्तं करनिकरशतै दिव्यासिंहं नमामि। इति श्री ब्रह्मांडपुराणे प्रह्लादोक्तं श्रीनरसिंहकवचं संपूर्णं। हरिः ओम्।